रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः त्रयोदशः पाठः अमृतम् संस्कृतम् विश्वस्य उपलब्धासु भाषासु संस्कृत भाषा प्राचीनतमा भाषा अस्ति भाषेयम् अनेकाशाम् भाषानाम् जननीमता प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षितः संस्कृतस्य महत्त्वविषये केनापि कथितम् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इयं भाषा अतीव वैज्ञानिकी केचन कथयन्ति यत् संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा अस्याः वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धम् अस्ति कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमं कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धम् अस्ति गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमं आर्यभट्टः अकरोत् चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम् संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं रसायनशास्त्रं खगोलविज्ञानं ज्योतिषशास्त्रं विमानशास्त्रम् इत्यादीनि उल्लेखनीयानि संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति यथा सत्यमेव जयते वसुधैव कुटुम्बकं विद्यामृतमश्नुते योगः कर्मसु कौशलम् इत्यादयः सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते एषा धारणा समीचीना नास्ति संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति महापुरुषाणां मतिः उत्तमजनानां धृतिः सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयं तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत् उक्तं च अमृतं संस्कृतं मित्र सरसं सरलं वचः भाषासु महनीयं यत् ज्ञानविज्ञानपोषकम् शब्दार्थः भाषेयं भाषा इयं यह भाषा मता मानी गई है निधि खजाना विचार्य विचार कर वांग्मयम् साहित्य अनुपमम् अतुलनीय जगति संसार में रसायन शास्त्रम् रसायन शास्त्र खगोल विज्ञानम् अंतरिक्ष विज्ञान धृति ही धैर्य पोषकम् समर्थक अभ्यासः उच्चारणं कुरुत उपलब्धासु संगणकस्य चिकित्साशास्त्रं वैशिष्ट्यं भूगोलशास्त्रं वाङ्मये विद्यमानाः